गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम्। अत्र लोकानां सृष्टिः उच्यते। कान् लोकान् असृजत इति आह अम्भो मरीचिर्मरम् आपः एतान् चतुरः लोकान् असृजत। आदौ क्रमः उच्यते आकाशादिक्रमेण अंडमुत्पाद्य अम्बप्रभृतीन् लोकान् असृजत इति। आकाशादिक्रमेण इति किमर्थम् इत्युक्ते सृष्टिः यत् ह्यस्तने पाठे अवोचं तदेव पुनरपि संक्षेपेण उक्त्वा तस्य सारम् अग्रे गमिष्यावः। सृष्टेः क्रमः उपनिषत्सु विविधप्रकारा दृश्यते। तेषां समन्वयार्थम् अत्रोच्यते आकाशादिक्रमेण इति। आकाशादिक्रमेण अंडमुत्पाद्य ततः परम् अम्बप्रभृतीन् लोकान् असृजत। तेन किं भवति? अन्यत्र उक्तसृष्टिक्रमः अत्रोक्तसृष्टिक्रमः एतयोः उभयोः समन्वयः भवति। नो चेत् सृष्टिक्रमः अन्यथा इति भाति। एकत्र एकविधः अन्यत्र अन्यविधः, तत्र सन्देहो जायेत। तत् अन्योपि विषयः ह्यस्तनपाठे विचारितः। कस्सः? कर्मकाण्डे सृष्टिः एवं किल। कर्मकाण्डार्थम् अत्र पश्य, एतदपि मया मनुस्मृतिपाठे उक्तमिति भाति। सृष्टेः वैविध्यं तत् प्रयोजनानुगुण्येन तत्तत् शास्त्रानुगुण्येन सृष्टेः अवगन्तव्या इति। कर्मकाण्डे कर्मफलार्थमुच्यते। तत्र सृष्टिकर्ता ईश्वरः कर्मफलं ददाति, ಅಂದರೆ जगत् कार्यकारणरूपम् अस्ति इति। ईश्वरः जगत् कार्यकारणरूपं सृजति चेत् అంటే कर्मफलरूपं। कार्यकारणरूपम् इत्युक्ते कर्मफलरूपं। जगत् कर्मफलरूपम् अस्ति चेत् कर्मणि कृते सति तत् फलं जनयति। कृतस्य कर्मणः फलं जनयति। एवम् अत एव जगत् स्वभावः एव अयं यत् कर्मानुगुण्येन फलं भवति इति जगत् सृष्टिक्रमः तत्र उच्यते। कर्म अहं कर्तुम् इच्छामि, इदं कर्मणि अस्मिन् कर्मणि कृते सति फलं भवति इति केनचित् उक्तं। कथम्? अस्य कर्मणः फलं किमपि कर्मणि कृते सति तस्य कर्मणः फलं जायते इति कथमुच्यते इत्युक्ते श्रुतिप्रमाणेन। श्रुतिप्रमाणमपि जगति विद्यमानसत्यानुगुण्येनैव करोति। श्रुतिप्रमाणमपि जगति को नियमः अस्ति? कर्मफलनियमो अस्ति। कर्मफलनियमः ईश्वरेणैव सृष्टः। अत एव तदानुगुण्येन श्रुतिरुपदिशति अस्य कर्मणः इदं फलम् इति। ಅಂದರೆ अस्य कर्मणः इदं फलमिति त्वदर्थमेव न वदामि, किन्तु जगत् स्वभावः एव अयम् इति। जगत् स्वभावः एव अयं सार्वजनिकः जगत् स्वभावः एवमस्ति। अत एव त्वयापि कृते चेत् कर्म तस्य फलं भवति इति। अत्र अन्योपि विषयः। ईश्वरः सृष्टिकर्ता किं सृजति? कर्मार्थं कालं सृजति। कर्म आचरणाय यद्यदपेक्षितं कर्मसामग्री कर्मकरणाय सामग्री किं काका अपेक्षिता? कक्क अपेक्षिता इत्युक्ते देशः अपेक्षितः, कालः अपेक्षितः, केचन अन्यकारकाण्यपेक्षितानि, पदार्थाः अपेक्षिताः। अस्मिन् काले अस्मिन् देशे इदं कर्मप्रकारः। कर्मप्रकारो अस्ति, कर्मसामग्री इत्युक्ते पदार्थाः सन्ति, देन् कर्ता अपि अस्ति। कर्तृनुगुण्येन फलं जायते। कर्त्रानुगुण्येन फलं जायते, कर्मसामग्री अनुगुण्येन फलं जायते।
देशानुगुण्येन फलं, कालानुगुण्येन फलं, पदार्थानुगुण्येन फलं। देशानुगुण्येन, कर्मानुगुण्येन एवं। अतएव एतत् सर्वं तत्र उपदिशति। कर्ता कः इत्युक्ते अधिकारी। कस्य कर्मणः को अधिकारी? कस्य कर्मणः को अधिकारी? अत्र अधिकारी, कर्मसामग्री, कर्मप्रकारः, कर्मप्रक्रिया। प्रकारः इत्युक्ते कर्मविधि, कर्मविधिः एवं अधिकारी, कर्मसामग्री इत्युक्ते अयं देशः, अयं कालः अपेक्षितः तत्कर्मार्थम्। अस्मिन् काले, अस्मिन् देशे अनेन सामग्रिणा, अनेन अधिकारिणा एवं कर्म, कर्मप्रकारोऽपि उक्तः। एवं कर्म कृते सति पुनः तत्र कर्मफलस्य कालमुच्यते। केषाञ्चित् कर्मणां फलम् अस्मिन्नेव जन्मनि भवति, केषाञ्चित् कर्मणां फलम् आगामि जन्मनि अथवा अन्यस्मिन् काले भवति। एवं किल? एतत् कर्मणां फलं कर्मफलयोः अयं सम्बन्धः जगति सृष्टः ईश्वरेण। स एव ईश्वरः तव कर्मानुगुण्येन फलं ददाति। एतत् सर्वं कर्मकाण्डार्थम् उच्यते सृष्टिः। अनन्तरम् उपासनाकाण्डार्थम्। उपासनाकाण्डार्थम् ईश्वरः कर्मकाण्डे यो कर्मरूपं, कर्मरूपम् इत्य कर्मफलम् एतदुक्तं, तत्सर्वम् उपदिष्टमस्ति तत्रापि। किन्तु तत्र कर्मफलापेक्षया ईश्वरविभूतित्वेन तत्र उपासनं क्रियते। हलो, कर्मकाण्डे कर्म आचरित्वा, आचर्य नास्ति, आचर्य, कर्म आचर्य तत् फलप्राप्त्यर्थं तत्र कर्मकाण्डसृष्टिः उच्यते। किन्तु उपासनाकाण्डे कर्मफलम्, अधिकारी, देश, कालादयः ये उच्यन्ते ते अपि सन्ति, न निराक्रियन्ते। किन्तु तत्सर्वम् ईश्वरविभूतित्वेन वर्णयति। तत्सर्वम् ईश्वरस्य विभूतिरस्ति, महिमा। अतएव तादृश ईश्वरः स्वयम् एवं कर्मरूपेण, देशकालरूपेण सर्वम् आत्मानं प्रत्युपस्थाय आत्मानं सृष्ट्वा लोकानुग्रहं करोति। तादृशः ईश्वरः इति ईश्वरमहिमानं विभूतिम् उपास्ते। तत्र ईश्वरविभूतित्वेन तद् ज्ञायते, ईश्वरमहिमा। तथा ईश्वर एवं महिमानं, एवं महिमावन्तम् ईश्वरं यदा उपास्ते तस्य फलं जायते। किं? तत्र लोकप्राप्तिर्भवति। अत्र कर्मणः फलं भवति, किन्तु तत्र कर्मणः फलं न जायते, किन्तु उपासनस्य फलं। कर्मफल उपासनफलयोरपि भेदो अस्ति। कर्मफलं तु कर्मणः फलमेव भवति। तत्र लोकं गच्छति, स्वर्गादिलोकं, तत्र देवाः फलानि ददति। तत्र कर्मफलं देवाधीनो भवति। देवानाम् अधीने स्थित्वा कर्मफलं प्राप्नोति। तैः सह वसन् कर्मफलं सुखम् अनुभवति। किन्तु ब्रह्मलोके उपासनाफलतया यदा ब्रह्मलोकं गच्छति, तत्र कर्मफलम् अन्यः न ददाति। अत्र स्वर्गे देवाः कर्मफलं ददति। अत्र तु स्वयमेव कर्तुं शक्नोति। ब्रह्मलोके स्वयं कर्मफलदाता भवति, स्वयं कर्मफलदाता भवति। स्वर्गे अत्र भूलोकस्थितजीवः पुण्यकर्माणि आचर्य अनुष्ठाय तस्य फलं स्वर्गे देवैर्दत्तं फलम् अनुभवन्ति। देवैः सह जीवन् देवैः दत्तं फलं सुखम् अनुभवति। अत्र तु देवाः न सन्ति ब्रह्मलोके, स्वयं देवभूतो भवति, स्वयं देवतात्मा भवति। अतएव स्वसङ्कल्पेनैव सुखानि जनयति। भेदं पश्य। एतदुक्तं किं मया?
स्वसङ्कल्पेनैव सुखानि जनयति। अत एव उपासनाफलं कर्मफलम् अत्र तु साम्यम् एकमस्ति, कर्मफलम् एकमेव। अतः किञ्चित् भेदो अस्ति इति वक्तव्यम्। अत्र तु ईश्वरः कर्मफलं ददाति, कर्मणः फलं ददाति। यथा कर्म कृत्वा तस्य वेतनं गृह्णाति, वेतनवत्। अत्र तु ब्रह्मलोकं तु वेतनवद् न दीयते, किन्तु कर्मकृतत्वात् तस्य पुरस्कारवद् दीयते। ब्रह्मलोकः ईश्वरेण दीयते, उपासकाय पुरस्कारवद् दीयते। अयं तु उपासनं कृतवान् इति तेन उपासनेन सन्तुष्टः सन् पुरस्कारवद् ददाति। स्वर्गलोकस्तु कर्मणः फलरूपेण दीयते, तत्र तु उपासनाफलं तु पुरस्कारवद् दीयते, वेतनवद् न दीयते। वेतनवन्नास्ति किन्तु पुरस्कारवद् दीयते। तदपि स्वयमेव देवतारूपो भूत्वा स्वसङ्कल्पेनैव अपेक्षितसुखान् स्वयमेव जनित्वा सुखानि अनुभवति। न केवलम् आत्मार्थम् अन्यस्मै अपि दातुं शक्नोति। न केवलम् अयं तु सिद्धपुरुषः, अष्टसिद्धयो भवन्ति, न केवलम् आत्मार्थं जनयति, अन्यस्मै अपि जनयितुं शक्नोति। अन्यस्मै इत्युक्ते अन्यभक्तानां कृते। अत एव अयं देवतारूपो भवति इति तेषाम् उपासनमपि कर्तुं शक्यते। ये ब्रह्मलोकवासिनः सन्ति, ब्रह्मलोकवासिनः देवतात्मभूताः भवन्ति, तेषाम् उपासनेन फलं जायते। तेषाम् उपासनेन ते अनुगृह्णन्ति, फलं ददति। कुतः? ते सङ्कल्पसिद्धाः, सिद्धसङ्कल्पाः। सङ्कल्पमात्रेण यदिच्छन्ति तज्जायते। अत एव सङ्कल्पसिद्धाः ते इति ते ब्रह्मलोकवासिनः भक्तान् अनुग्रहीतुं शक्नुवन्ति। अयं तु भेदः। अत्र तु कर्मणः फलं दीयते, देवैर्दीयते, अत्र स्वर्गलोके अथवा भूलोके वा। उपासकस्य कर्मफलं न दीयते, किन्तु उपासनायाः फलपुरस्कारत्वेन देवतात्म शक्तिर्दीयते, देवतात्मभावः दीयते। देवतात्मभावः इत्युक्ते देवतारूपः, देवताशक्तिः दीयते। देवतारूपं देवताशक्तिरेव दीयते। देवतारूपं देवताशक्तिं सम्प्राप्य इत्युक्ते हिरण्यगर्भस्य अंशो भवति इत्यर्थः। हिरण्यगर्भस्य अंशो भवति। ब्रह्मलोके सगुणब्रह्मणः अंशो भवति। अत्र तु स्वर्गे देवता अंशो इन्द्रस्य अंशो न भवति। इन्द्रात् पृथकेव तिष्ठति। इन्द्रात् पृथक् तिष्ठति। तत्र ब्रह्मलोके तु इन्द्रस्य अंशो, हिरण्यगर्भस्य अंशो भवति। अत एव हिरण्यगर्भसमानशक्तिं समानवैभवं वा प्राप्नोति, सङ्कल्पशक्तिम्। अत एव हिरण्यगर्भवत् स्वसङ्कल्पेनैव अपेक्षितभोगान् स्रष्टुम् अन्यस्मै अनुग्रहीतुं वा शक्नोति। आत्मने स्रष्टुं शक्नोति सङ्कल्पमात्रेण, अथवा अन्यस्मै वा दातुं शक्नोति। अयं भेदः। स्वर्गस्तु कर्मफलरूपेण भवति, ब्रह्मलोकस्तु उपासनाफलरूपेण। उपासनाफलरूपेण देवतात्मभावः, स्वकीयसङ्कल्पशक्तिः। अत्र तु कर्मणा किं जायते? कर्मणः फलत्वेन लोकप्राप्तिर्भवति, वेतनत्वेन दीयन्ते, सुखं देवतैः कर्मफलं दीयते, स्वयं स्वसङ्कल्पेन सुखभोगान् स्रष्टुं न शक्नोति। स्वसङ्कल्पेन सुखभोगान् स्रष्टुं न शक्नोति। देवैर्दातव्या भवति। देवाः एव ददति। किन्तु देवानां सन्निधौ वसति, देवाः सुखभोगान् ददति। एवं भेदः। अत एव कर्मार्थं सृष्टिः किमर्थमुच्यते इत्युक्ते कर्मफले विश्वासार्थं,
विश्वासेन कर्म आचरणार्थं तत्र देवताभक्तिः किमर्था कर्मफलार्थमेव देवताभक्तिः तत्र देवता ईश्वरो वा भवेत् इन्द्रो वा भवेत् ते सर्वेपि कर्मफलदातारः कर्म अनुष्ठानाय अनुकूलत्वकर्तारः सी कर्मकरणाय अपेक्षित सामग्री ददति उत्तम देशम उत्तम कालं ददति अंद्रे कर्मणः अंगभूतान् किं कुर्वन्ति योजयन्ति कर्माचरणाय अंगभूतान् देशकालादि सामग्रीन् अंगभूतां योजयन्ति इत्युक्ते ददति तस्य फलमपि ददति अत एव तत्र देवानाम् आदरः पूजा किमर्थं देवाः पूजिते सति पुण्यं जनयति तत् पुण्यं फलं जनयति देवाः पूजां स्वीकृत्य तस्य संकल्पानुगुण्येन फलं ददति इति इत्येतत् ज्ञानार्थं कर्मकाण्डसृष्टिः कर्म आचरणार्थं तत्र देवानां पूजा किमर्था ते कर्मफलं दातुं समर्थाः इति दीयते पूज्यन्ते देवाः तत्र देवाः इन्द्रादयो पूज्यन्ते ऋषयः पूज्यन्ते ईश्वरो वा पूज्यते ईश्वरोपि तत्र ईश्वरः ऋषयः देवाः तस्य अंगभूता भवन्ति ईश्वरस्य अंगभूता भवन्ति ईश्वरः स्वकीयसेवकैः सह सेवक इत्युक्ते अधिकारिणः इति वक्तव्यः इन्द्रादयः ऋषयः तस्य ईश्वरस्य अधिकारिणः इत्युक्ते आफीसर्स् अत एव फलम् ईश्वरेण दीयते अधिकारिणां साहाय्येन दीयते इन्द्रं प्रेषयति इन्द्रः ईश्वरस्य अधिकारी आफीसर् भवति कर्मफलार्थं साक्षात् वा ददाति तेषां मुखेन वा ददाति यथा कथञ्चित् ददाति तत्र तु ते कर्मकर्तुः पृथक् स्थित्वा फलं ददति उपासने किं भवति ईश्वरं पूजयति ईश्वरस्य अंगभूताः ये सन्ति ऋषयः देवाः सूर्य चंद्र पृथिवी मनुष्याः प्राणिनः सर्वेपि ईश्वरस्य अंगभूतत्वेन उपासना क्रियते विश्वरूपत्वेन अत्र ईश्वरः एव व्यापको भवति उपासने ईश्वरः व्यापको भवति एते सर्वेपि ईश्वरस्य अंगभूताः एव कर्मापि अंगभूत एव ईश्वरस्य विभूतेः उपासनं क्रियते तत्र तदा किं भवति ईश्वरस्य स्वयं ईश्वरस्य अंगभूतो भवति तेन स्वकीय संकल्पशक्तिरायाति ईश्वर रूपं धारयति ईश्वर समान रूपं धारयति ईश्वर समानलोके वसति हिरण्यगर्भस्य समानलोके ब्रह्मलोके वसति समान रूपं धारयति समान संकल्पं समान शक्तिः अस्ति तदा स्वकीय संकल्पेनैव सुखभोगान् जनयति आत्मार्थं वा अन्यजीवार्थं वा सुखभोगान् जनयित्वा अनुगृह्णाति एवं उपासनस्य फलं पुरस्काररूपेण ईश्वरः ददाति तेन स्वकीय ईश्वरस्य अवयवभूतः किमुच्यते सलोकतां प्राप्नोति समानलोकता समानरूपं समानशक्तिः समान इत्युक्ते अंगभूतशक्तिः सदृशशक्तिः ईश्वरस्य सदृशशक्तिः सदृशशक्तिः सदृशमहिमा अस्य भवति सदृशशक्तिः समानशक्तिरित्युक्ते अन्य अष्टसिद्धयः सर्वापि आयान्ति एकां शक्तिं विहाय का सा जगत् सृष्टिस्थितिलय शक्ति मात्र ईश्वरे तिष्ठति अन्य ब्रह्मलोकवासिनां ईश्वर समान शक्तिः ईश्वर समान विभूतिः ईश्वर समान संकल्प शक्तिः भवति अन्यस्मिन् सर्वस्मिन् विषये एकं विहाय जगद्व्यापारवर्जम् इति ಒಂದು सूत्रमस्ति ब्रह्मसूत्रम् अन्तिमसूत्रं जगद्व्यापारवर्जं न अन्तिम अल्ल अन्तिमात् किञ्चित् द्वितीयमिति पूर्वान्त्यः चतुर्थः जगद्व्यापारवर्जम् इति जगत् सृष्टिस्थितिलयं विहाय अन्यस्मिन् सर्वस्मिन् ईश्वर समानो भवति
एवम् ईश्वर समानरूपं धारयति, समानलोकः, समानरूपं, समानशक्तिः, समान अनुग्रहणशक्तिः एवम्। अत एव ब्रह्मलोकवासिनः पूज्यन्ते, ईश्वरवदेव पूज्यन्ते। तादृशफलं ते अपि ददति। इदु अत एव उपासनानुगुण्येन सृष्टिर्वक्तव्या। अत एव जगत्सृष्टिः कर्मकाण्डे कर्मार्थमुच्यते, उपासनाकाण्डे ईश्वरः एव जगदाकारेण परिणमति। जगत् ईश्वर परिणामसृष्टिः तत्र उच्यते, जगदाकारेण परिणमति। कर्मकाण्डे द्वैतमपि युज्यते, द्वैतसृष्टिरपि। द्वैतसृष्टि इत्युक्ते जगत् पृथक् ईश्वरः पृथक् इति। तत्र तु कर्मार्थमेव ईश्वरः अपेक्षितः, तावदेव। अत्र तु उपासने सर्वजगद्रूपेण ईश्वरः एव तिष्ठति, विश्वरूपः भवति ईश्वरः। सो कर्मकाण्डे विश्वरूपो भवेत्, किन्तु जीवः विश्वरूपे मनः न ददाति। कर्मकाण्डे कर्मफलार्थम् ईश्वरः एकत्र लोके वसति वा, सर्वलोकेषु जगदाकारेण भवति वा, तत्र आग्रहो नास्ति। अहम् ईश्वरं पूजयामि, मत्सङ्कल्पानुगुण्येन पुण्यं ददाति, कर्मफलं ददाति, तावदेव। ईश्वरः सर्वव्यापको भवेत् अथवा एकस्मिन् लोकवासी वा भवेत्। लोकवासी इत्युक्ते वैकुण्ठे वा कुत्रचित् लोकवासी वा भवेत्, न दोषः। सर्वव्यापकत्वं तत्र अनिवार्यं न भवति। ईश्वरस्य सर्वव्यापकत्वम् अनिवार्यं न भवति। कर्मकाण्डे ईश्वरं पूजयामि, स कर्मफलं ददाति, तावदेव। उपासनाकाण्डे उपासकः ईश्वरस्य अंशभूतो भवति, एकः अंशः। सर्वमपि जगत् ईश्वररूपो भवति, ईश्वरस्य विभूति। ईश्वरः सर्वव्यापकः। तत्र अत एव उच्यते, अत्र पश्य, कर्मकाण्डे पञ्चमहायज्ञानि यत्र क्रियन्ते, पञ्चमहायज्ञाः क्रियन्ते, पुंलिङ्गः। तत्र ऋषयः, देवाः, पितरः, मनुष्याः, भूतानि च, एते सर्वेपि देवाः पूज्यन्ते, किन्तु ईश्वरस्य अधीन अधिकारिणः इति, ईश्वराधीन आफीसर्स् इति, ईश्वराधीन अधिकारिणः इति। ईश्वरं यथा पूजयामि, येषु अपि आदरं दर्शयामि। एते ईश्वराधीन कर्मकर्तारः इति। ईश्वर आज्ञां गृहीत्वा कर्म कुर्वन्ति, फलं ददति। मम कर्मणि अनुग्रहं कुर्वन्ति, कर्मफलेपि अनुग्रहं कुर्वन्ति इति। ते ईश्वरस्य अधिकारिणः, ईश्वरस्य सेवकाः इति पूज्यन्ते। कर्मफलदाने, कर्म आचरणे एते सहकुर्वन्ति इति। किन्तु उपासनाकाण्डे एते सर्वे ईश्वरविभूतयो भवन्ति। उपासनाकाण्डे ईश्वरस्य अधिकारिणो न भवन्ति, ईश्वररूपा एव भवन्ति। भेदं पश्य। विश्वरूपम् उपास्ते, विश्वरूपम् उपास्ते। अत एव एते मनुष्य, पितरः, प्राणिनः सर्वेपि ईश्वरस्य विभूतयः, ईश्वरस्य अंशभूताः भवन्ति, ईश्वरस्य हस्तपादादिवत् भवन्ति। अत एव ईश्वरस्य अंशभूताः ईश्वरस्य अवयवाः इति पूज्यन्ते। ईश्वरः सर्वव्यापकः इति यदा उच्यते उपासनाकाण्डे सर्वव्यापकत्वं तु ईश्वरस्य अवयवभूताः इति पूज्यन्ते। अस्ति, इतोपि समयः अस्ति। ईश्वरस्य अवयवभूताः इति पूज्यन्ते, किन्तु वेदान्ते यत् सर्वव्यापकत्वम् उक्तं न तादृशं। तत्र सगुणसर्वव्यापकत्वं, सगुणब्रह्मणः सर्वव्यापकत्वम् इत्युक्ते ईश्वरः, ईश्वरस्य अवयवाः, अवयवी भेदो अस्ति, अवयवी। अत्र पश्य, माध्वानाम् ईश्वरः कर्मकाण्ड ईश्वरवद् भाति, द्वैतिनाम् ईश्वरः। विशिष्टाद्वैतिनाम् ईश्वरः उपासनाकाण्डे अन्तर्भूता भवति। वयमपि तेषाम् ईश्वरबुद्धिं, तेषां सिद्धान्तम् अङ्गीकुर्मः,
किन्तु तेषां सिद्धान्तं कर्मकाण्डे एव अन्तर्भवति द्वैतिनां सिद्धान्तः अस्मत् कर्मकाण्डे एव अन्तर्भवति। विशिष्टाद्वैतिनां सिद्धान्तः अस्मत् उपासनाकाण्डे अहङ्ग्रहोपासने अन्तर्भवति। एतद् अतिरिक्तः ज्ञानकाण्डमस्ति यत् अस्मत् सिद्धान्ते अस्ति, तेषां सिद्धान्ते नास्ति। अत्र तु स्वयम् ईश्वरभूतः एव, औपाधिकभेदो नास्ति। कर्मफलम् ईश्वरः जीवभेदो नास्ति। सर्वं ब्रह्मैव, जगदपि ब्रह्मैव, जगत् ईश्वरात् पृथक् नास्त्येव। तत्र कर्मफलं तत्र स्वर्गलोके आत्मना कृतानां पुण्यकर्मणां फलम् इन्द्रादयः ददति स्वर्गलोके। ब्रह्मलोके स्वयं संकल्पेन सुखभोगान् जनयति। ब्रह्मज्ञाने सति संकल्पेनापि न जनयति, स्वयम् आनन्दस्वरूप तिष्ठति। स्वयं सर्वमपि जगत् स्वयमेव भवति। तत्र संकल्पमपि अनपेक्षितं। स्वर्गे आराधनमपेक्षितं, आराधिते सति ईश्वरः स्वसंकल्पेन जनयति। अत्र स्वर्गस्थित सुखभोगी स्वसंकल्पेन सुखं जनयितुं न शक्नोति, किन्तु संकल्पे कृते ईश्वरः ददाति। ईश्वरं स्मरति, ईश्वरम् इत्युक्ते इन्द्रादिदेवान् स्मरति, स्मरणमात्रेण ते इन्द्रादयः ददति, किन्तु स्वयं संकल्प्य सुखभोगान् जनयितुं न शक्नोति। ब्रह्मलोके स्वयं स्वसंकल्पेनैव सुखभोगान् जनयितुं शक्नोति। संकल्पमात्रेण सुखभोगाः आयान्ति। ब्रह्मज्ञाने संकल्पमपि अनपेक्षितं, तत् सुखभोगाः बाह्यपदार्थेभ्यः नायाति सुखम्, आत्मैव सुखस्वरूपं तिष्ठति। संकल्पमपि अनपेक्षितं, सुखभोगाः बाह्यतः नायान्ति, स्वयमेव आनन्दस्वरूपो भवति, स्वयं जगद्रूपो भवति, स्वयं सर्वव्यापको भवति। एतत् त्रिविधं यद्युक्ते द्वैतं, विशिष्टाद्वैतम्, अद्वैतमिति। अद्वैतिनः पृथक् इति, द्वैतिनः पृथक् इति न। अद्वैतिनां सिद्धान्ते द्वैतं विशिष्टाद्वैतम् अन्तर्भवत्येव। अद्वैतिनां सिद्धान्ते दर्शने, सिद्धान्ते इत्युक्ते तेषां दर्शने, इन् देर् फिलासफि, द्वैतं कर्मकाण्डस्तरे गृह्णीमः, विशिष्टाद्वैतम् अहङ्ग्रहोपासने गृह्णीमः। किन्तु अहङ्ग्रहोपासनमपि क्रममुक्त्यर्थमुच्यते। तर्हि स्वर्गलोकप्राप्तिः कर्मकाण्डं किमर्थमुच्यते? कर्मकाण्डं किमुच्यते? सुखफलभोगाय। आदौ सुखफलम् अनुभवति, कर्मणः फलं स्वर्गे वा अत्र भूलोके वा अनुभवति। असकृत् अनुभूय वैराग्यं प्राप्य ब्रह्मलोकाय योग्यो भवति। ब्रह्मलोकप्राप्त्यर्थं स्वर्गादि भूलोक स्वर्गलोक सुखेभ्यः वैराग्यं प्राप्नुयात्। भूलोक स्वर्गलोक सुखेभ्यः विरक्तः सन् ब्रह्मलोकप्राप्तये वा अथवा ब्रह्मज्ञानप्राप्तये वा योग्यो भवति। ಅಂದರೆ अहङ्ग्रहोपासने कृते ब्रह्मलोकं प्राप्नोति, साक्षात् वेदान्तविचारे कृते ब्रह्मज्ञानं प्राप्नोति। साक्षात् वेदान्तविचाराय वा ब्रह्मोपासनाय वा वैराग्यमपेक्षितं स्वर्गलोकपर्यन्तसुखेभ्यः। अत एव सुखप्राप्त्यर्थं स्वर्गं प्राप्नोति, कर्म आचरति, स्वर्गं गच्छति, सुखानि अनुभवति, तेन मनःशुद्धिर्भवेत्। तदा किं भवति? तत् सुखानि अनुभूय मनसि किञ्चित् संस्कारो जायते, कश्चन संस्कारो जायते। तेन किं भवति? अल्पजीवः अल्पबुद्धिर्न भवति, किञ्चित् व्यापकबुद्धिः, उत्तमः सज्जनः संस्कारवान् भवति, वेरि कल्चर्ड् मैन् भवति। कल्चर्ड् मैन् भूत्वा तदा उभयमपि भवति। कल्चर्ड् मैन् संस्कारवान् पुरुषो भवति, उत्तमजनः धार्मिकः संस्कारवान् पुरुषो भवति। लिटिल वैट कल्चर्ड मैन ಅಂದರೆ ಸ್ವಲ್ಪ ಆರ್ಟ್ ಕಲ್ಚರು ಇದೆಲ್ಲ ಇರುತ್ತಲ್ಲ, ಸ್ವಲ್ಪ ಸಫಿಸ್ಟಿಕೇಟೆಡ್ ಅದೆಲ್ಲ ಬರುತ್ತದೆ. ತತ್ಸರ್ವಂ ಆಯಾತಿ, ತತ್ಸರ್ವಂ ಪ್ರಾಪ್ನೋತಿ, ಪುನಃ ಕರ್ಮಫಲೇಭ್ಯಃ ಸ್ವರ್ಗಸುಖೇಭ್ಯಃ ವಿರಕ್ತೋ ಭವತಿ, ತದಾ ಬ್ರಹ್ಮಲೋಕಾಯ ಅಹಂಗ್ರಹೋಪಾಸನಾಯ ಯೋಗ್ಯೋ ಭವತಿ, नो चेत् योग्यता नायाति। अतएव कर्माचरणं स्वर्गलोक प्राप्तिः एवं मनुष्यं संस्कारवन्तं करोति, कर्मफलात् स्वर्गलोकात् वैराग्यं जनयति। उभयार्थं, स्वर्गलोकात् वैराग्यार्थं
ಸ್ವರ್ಗಲೋಕ ಸುಖಾನುಭವಾಯ ಕಿಂಚಿತ್ ಕಲ್ಚರ್ಡ್ ಪರ್ಸನ್ ಭವೇತ್, ಸಂಸ್ಕಾರವಾನ್ ಭವೇತ್. ತಾದೃಶ ಸಂಸ್ಕಾರಂ ಜನಯತಿ ತಾದೃಶ ಸುಸಂಸ್ಕೃತಃ ಮನುಷ್ಯಃ ಬ್ರಹ್ಮಲೋಕಾರ್ಥಂ ಕರ್ಮ ಆಚರಿತುಂ ಶಕ್ನೋತಿ. ಅತ್ಯಂತ ಪೆಟ್ಟಿ ಪುರುಷಃ, ಪೆಟ್ಟಿ ಇತ್ಯುಕ್ತೆ ಅತ್ಯಂತ ಅಲ್ಪ ಜನಃ, ಈರ್ಷಾ ದ್ವೇಷಾದಯಃ ಅತಿ ಅಲ್ಪಗುಣಾಃ ದುರ್ಗುಣಾಃ ಯಸ್ಯ ಸಂತಿ ಸ ಬ್ರಹ್ಮಲೋಕ ಪ್ರಾಪ್ತ್ಯರ್ಥಂ ವಾ ವೇದಾಂತ ವಿಚಾರಾಯ ವಾ ಯೋಗ್ಯೋ ನ ಭವತಿ. ಕಿಂಚಿತ್ ಪರ್ಸನಾಲಿಟಿ ಭವೇತ್. ಸಂಸ್ಕಾರಃ ಇತ್ಯುಚ್ಯತೆ ಅಶ್ಮತ್ ಭಾಷಾಯಾಂ, ಸಾಂಪ್ರದಾಯಿಕ ಭಾಷಾಯಾಂ. ಆಧುನಿಕ ಭಾಷಾಯಾಂ ಯು ಹ್ಯಾವ್ ಎ ವೆರಿ ಕಲ್ಚರ್ಡ್ ಗುಡ್ ಪರ್ಸನಾಲಿಟಿ ಇತಿ ವದಂತಿ. ಎ ಕಲ್ಚರ್ಡ್ ಗುಡ್ ಪರ್ಸನಾಲಿಟಿ ಇತಿ ಏಕಃ. ದೆನ್ ಸ್ವರ್ಗಲೋಕಪರ್ಯಂತ ಸುಖಭೋಗೇಭ್ಯಃ ವೈರಾಗ್ಯಂಚ. ದಟ್ ಮೀನ್ಸ್ ಎ ಮೆಚುರಿಟಿ ಆಫ್ ದ ಮೈಂಡ್, ಮನಸಃ ಪರಿಪಾಕಃ ಅಪೇಕ್ಷಿತಃ. ಎ ಕಲ್ಚರ್ಡ್ ಪರ್ಸನಾಲಿಟಿ, ಎ ಪರಿಪಕ್ವ ಮೈಂಡ್, ಎ ಮೆಚೂರ್ ಪರ್ಸನಾಲಿಟಿ. ಅದು ಪಡ್ಕೊಂಡ ನಂತರ ದೆನ್ ಬ್ರಹ್ಮಲೋಕಾಯವ ವೇದಾಂತಾಯವ ಯೋಗ್ಯೋ ಭವತಿ. ಅತಯೇವ ಸ್ವರ್ಗಾರ್ಥಂ ಕರ್ಮ ಕರೋತಿ ಚೇತ್ ಕರೋತು ನಾಮ. ಕುತಃ ತತ್ರ ಧರ್ಮಮಾರ್ಗೇಣೈವ ಸದ್ಗುಣಾನಾಂ ಆಚರಣೇನ ಉತ್ತಮಕರ್ಮಣಾಂ ಆಚರಣೇನೈವ ಸ್ವರ್ಗಪ್ರಾಪ್ತಿರ್ಭವತಿ. ಅತಯೇವ ತತ್ರ ಸ್ವರ್ಗಪ್ರಾಪ್ತ್ಯರ್ಥಂ ವಾ ಕುರ್ಯಾತ್ ನಿಷ್ಕಾಮಶ್ಚೇತ್. ನಿಷ್ಕಾಮ ಕರ್ಮ ಕರೋತಿ ಚೇತ್ ಕರ್ಮಯೋಗತ್ವೇನ ತತ್ ಪರ್ಸನಾಲಿಟಿ ಡೆವಲಪ್ಮೆಂಟ್ ಇತಿ ಯದುಚ್ಯತೆ ತತ್ ಸಂಸ್ಕಾರಾರ್ಥಂ ಕರ್ಮ ಕ್ರಿಯತೆ ಅಂತಃಕರಣ ಶುದ್ಧ್ಯರ್ಥಂ ಇತ್ಯುಕ್ತೆ ಅಂತೆ ಇಂದ್ರಿಯ ಮನೋಭ್ಯಾಂ ಪರಿಪಕ್ವ ಇಂದ್ರಿಯ ಮನಸಾಂ ಜನನಾಯ అంటే ಪರ್ಸನಾಲಿಟಿ ಡೆವಲಪ್ಮೆಂಟ್, ಎ ಗುಡ್ ಪರ್ಸನಾಲಿಟಿಗೋಸ್ಕರ ಕರ್ಮ ನಿಷ್ಕಾಮತೆಯ ಕುರ್ಯಾತ್. ವೈರಾಗ್ಯಂ ಜಾಯತೆ ಪರ್ಸನಾಲಿಟಿ ಚ ಭವತಿ ಉತ್ತಮ. ನೋ ಚೇತ್ ಕೇವಲಂ ಕರ್ಮ. ಕೇಚನ ಮನ್ಯಂತೆ ವಯಂ ಪುಣ್ಯಕರ್ಮ ಕುರ್ಮಃ ಇತಿ. ಪುಣ್ಯಕರ್ಮ ಕರೋತಿ ಚೇದಪಿ ತತ್ರ ಸಂಸ್ಕಾರಃ ತಾದೃಶ ಪರ್ಸನಾಲಿಟಿ ನಾಸ್ತಿ ಚೇತ್, ತತ್ರ ಸಂಸ್ಕಾರಃ ನಾಸ್ತಿ ಚೇತ್ ಸ್ವರ್ಗಮಪಿ ಗಂತುಂ ನ ಶಕ್ನೋತಿ. ಸ್ವರ್ಗೆ ಗತ್ವಾಪಿ ಸುಖಯೋಗ್ಯತಾ ನ ಭವತಿ. ತತ್ರ ಫಾರ್ ಎಕ್ಸಾಂಪಲ್ ಹೈಲಿ ಮ್ಯೂಸಿಕ್ ತಂದರು, ದಿಸ್ ಫೆಲೋ ಡಸಂಟ್ ಹ್ಯಾವ್ ಎ ಮ್ಯೂಸಿಕ್ ಸೆನ್ಸ್. ಅತ್ರ ಸಂಗೀತ ಸಂಸ್ಕಾರ ಏವ ನಾಸ್ತಿ, ಸೂಕ್ಷ್ಮ ಸಂಸ್ಕಾರಃ. ಕಶ್ಚನ ಉತ್ತಮ ಸಂಗೀತಂ ಗಾಯತಿ ತತ್ರ, ತತ್ ಅನುಭವಿತುಂ ಶಕ್ನೋತಿ ಕಿಂ? ಅನುಭವ ಯೋಗ್ಯತಾ ನಾಸ್ತಿ ಅಸ್ಯ ಅಲ್ಲವೇ? ಒಂದು ಬ್ಯೂಟಿಫುಲ್ ಪೇಂಟಿಂಗ್ ಉತ್ತಮ ಚಿತ್ರಂ ಆನಯತಿ, ಅಯಂ ತು ಚಿತ್ರಸ್ಯ ಅನುಭವೇ ಯೋಗ್ಯತೆ ಇವ ನಾಸ್ತಿ. ಅಂದರೆ ಪುಣ್ಯಬಲೇನ ಪದಾರ್ಥ ಆಯಾತಿ ಕಿಂತು ಸ್ವಯಂ ಅನುಭವಿತುಂ ನ ಶಕ್ನೋತಿ. ಅತಯೇವ ಸ್ವರ್ಗಗಮನಾಯ ಪುಣ್ಯೇ ಕೃತೆ ಸ್ವರ್ಗಂ ನ ಗಚ್ಚತಿ. ತದರ್ಥಂ ಸಂಸ್ಕಾರಃ ಅಪೇಕ್ಷಿತಃ. ಸಂಸ್ಕಾರಾಭಾವೇ ಅಸುರಾದಯಃ ಯೇ ಸಂತಿ ತೇಷಾಂ ಸ್ವರ್ಗಸುಖಮಪಿ ಸ್ವರ್ಗಂ ಗತೆ ಅಪಿ ತತ್ರ ಸುಖಂ ಅನುಭವಿತುಂ ನ ಶಕ್ನೋತಿ. ದೂರಾತ್ ದೃಷ್ಟ್ವಾ ಆಯಾತಿ. ಕಂಚಿತ್ ಕಾಲಂ ಸ್ಥಿತ್ವಾ ದೂರಾತ್ ದೃಷ್ಟ್ವಾ ಕಿಂಚಿತ್ ಮನಸಿ ಜಾಯತೆ ಕಿಂತು ತತ್ರಾಪಿ ಸುಖಭೇದೋ ಭವತಿ. ಸ್ವರ್ಗಸುಖೇ ಅಪಿ ಕಿಮುಚ್ಯತೆ ಉತ್ಕೃಷ್ಟ ನಿಕೃಷ್ಟ, ತತ್ರಾಪಿ ಮುಚ್ಯತೆ ಉಪರಿ ಅಧಃ. ಅದಕ್ಕೇನು ಹೇಳ್ತಾರಪ್ಪ, ಉಚ್ಚಾವಚ ಭೇದೋ ಅಸ್ತಿ. ಅಂದರೆ ಅಲ್ಲಿ ತರತಮ ಭೇದೋ ಅಸ್ತಿ ಸುಖಭೇದ. ಸರ್ವೇಷಾಂ ಸ್ವರ್ಗಗತಾನಾಂ ಸುಖಂ ಏಕರೂಪಂ ನ ಭವತಿ. ಅಸಂಸ್ಕೃತ ಅನ್ಕಲ್ಚರ್ಡ್ ಏನೋ ಒಂದು ಕೆಲಸ ಮಾಡಿದೆ ಎಂದು ಹೋಗಿಬಿಟ್ಟರೆ ಆ ಒಂದು ಕೆಲಸದಿಂದ ಪುಣ್ಯ ಬರುತ್ತದೆ. ಏಕಸ್ಯ ಕರ್ಮಣಃ ಫಲತ್ವೇನ ಸ್ವರ್ಗಂ ಆಯಾತಿ ಕಿಂತು ಅಸ್ಯ ಸಂಸ್ಕಾರೋ ನಾಸ್ತಿ. ಅತಯೇವ ಪುಣ್ಯಫಲಮಪೇಕ್ಷಿತಂ ಸಂಸ್ಕಾರೋಪಿ ಅಪೇಕ್ಷಿತಃ. ಕಸ್ಯಚಿತ್ ಸಂಸ್ಕಾರವಾನಸ್ತಿ ಕಿಂತು ಸ್ವರ್ಗಯೋಗ್ಯ ಪುಣ್ಯನ್ನಾಸ್ತಿ. ಅತಯೇವ ಸ್ವರ್ಗಂ ಗಂತುಂ ನ ಶಕ್ನೋತಿ. ಮನುಷ್ಯಲೋಕೆ ಏವ ಸಂಸ್ಕಾರವಾನ್ ತಿಷ್ಠತಿ. ಕಸ್ಯಚಿತ್ he has got a very good personality, highly gentle, cultured man, but he doesn't have a punyam, ಸ್ವರ್ಗಯೋಗ್ಯಂ ಪುಣ್ಯಂ. ತದಾ ಕಿಂ ಭವತಿ? ಉತ್ತಮ ಸಂಸ್ಕಾರವಾನ್ ಮನುಷ್ಯಲೋಕೆ ಜಾಯತೆ, ಮನುಷ್ಯಲೋಕೆ ಏವ ತತ್ ಸಂಸ್ಕಾರ ರೂಪ ಫಲಂ ಅನುಭವತಿ. ಅಂದರೆ ಏನು? ಹೈಲಿ ಕಲ್ಚರ್ಡ್ ಮ್ಯಾನ್ ಅಂದರೆ ಎ ಕಲ್ಚರ್ಡ್ ಸಫಿಸ್ಟಿಕೇಟೆಡ್ ಎಂಜಾಯ್ಮೆಂಟ್ಸ್ ಹಿ ಕ್ಯಾನ್ ಎಂಜಾಯ್, ಬಟ್ ದಟ್ ರಿಚ್ನೆಸ್ ಇರಲ್ಲ. ರಿಚ್ನೆಸ್ ಅಂದರೆ ಯಥಾ ಸ್ವರ್ಗಲೋಕೆ ಯಾದೃಶ ಸುಖ ಭೋಗ ಪದಾರ್ಥ ಬಾಹ್ಯ ಸುಖಾನಿ ನ ಸಂತಿ. ಯೋಗ್ಯತೆ ಇದೆ. ಸಪೋಸಿಂಗ್ ಎ ಪರ್ಸನ್ ಒಂದು ಆಫೀಸರ್ ಆಗಿ ಇನ್ನೊಬ್ಬರಿಗೆ ಆರ್ಡರ್ ಮಾಡಿ ಟೈಮ್ ಆಗ್ತಾ ಇದೆ, ಇನ್ನೊಬ್ಬರಿಗೆ ಅಂದರೆ ಒಂದು ಮ್ಯಾನೇಜ್ಮೆಂಟ್ ಮಾಡುವ ಯೋಗ್ಯತೆ ಇದೆ, ಬಟ್ ಮ್ಯಾನೇಜ್ಮೆಂಟ್ ಪದವಿ ಸಿಗಲಿಲ್ಲ ಅಲ್ಲವೇ?
ಸುಖ ಭೋಗಗಳು, ಕಲ್ಚರ್, ಮ್ಯೂಸಿಕ್ ಎಲ್ಲ ಎಂಜಾಯ್ ಮಾಡುವಂಥ ಯೋಗ್ಯತೆ ಇದೆ. ಬಟ್ ದೆರ್ ಇಸ್ ನೋ ಮ್ಯೂಸಿಕ್. ಯಾರು ಹೇಳುವರಿಲ್ಲ, ಅವರಿಗೆ ಮ್ಯೂಸಿಕ್ ಹಾಡುವರಿಲ್ಲ ಎದುರಾಗಿ. He can enjoy the museum, but art museum, but there is no art museum for him. He is capable, but he is no music. ಅಂದರೆ ಸಂಸ್ಕಾರವಿದ್ದರೆ ಇರುತ್ತದೆ, ಬಟ್ ಆ ಭೋಗ ವಸ್ತುವಿಲ್ಲ. ಆ ಭೋಗ ವಸ್ತು ಸಿಕ್ಕಿತು, ಬಟ್ ಸಂಸ್ಕಾರವಿಲ್ಲ. ಎರಡು ಇದ್ದರೆ ಸ್ವರ್ಗಲೋಕ ಐ ಕ್ಯಾನ್ ಫುಲ್ಲಿ ಎಂಜಾಯ್. ಇಲ್ಲದಿದ್ದರೆ ಸಂಸ್ಕಾರ ಇರುತ್ತದೆ, ಬಟ್ ಆ ಭೋಗ ವಸ್ತುವಿಲ್ಲ. ಭೋಗ ಪದಾರ್ಥೋ ನ ಭವತಿ ಕಿಂತು ತಾದೃಶ ಭೋಗಯೋಗ್ಯ ಸಂಸ್ಕಾರ ಅಸ್ತಿ. ತಾದೃಶಾಯ ಕಿಮಪೇಕ್ಷಿತಂ ಸ್ವರ್ಗಲೋಕಭೋಗೆ ಆಸಕ್ತಿರಸ್ತಿ ಚೇತ್ ಸ್ವರ್ಗಂ ಪ್ರಾಪ್ನೋತಿ ಪುಣ್ಯಂ ಕೃತ್ವ. ವೈರಾಗ್ಯಮಸ್ತಿ ಚೇತ್ ಸ್ವರ್ಗಂ ತ್ಯಕ್ತ್ವಾ ಸಂಸ್ಕಾರ ಅಸ್ತಿ ಇತಿ ಬ್ರಹ್ಮಲೋಕಾರ್ಥಂ ಪ್ರಯತತೆ. ಅಸ್ತು. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಅಲ್ಲವೇ? ಓಂ ಓಂ.